शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायस्य अन्तिमश्लोकान् पठामः। अन्तिमश्लोकेषु अपि पञ्चषष्टितमश्लोकः अस्माभिः पूर्वकक्षायां पठितः। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु इत्ययं श्लोकः। अत्र किमुक्तं? शरणागतिः उक्ता। शरणागतिः उक्ता। अत्र शरणागतिः कस्मात् कारणात् उक्तः इत्युक्ते अर्जुनस्य मनसि द्वैधीभावः आसीत्। युद्धं करणीयं वा न वा? युद्धं कृतं चेत् पापं प्राप्स्यामि, पापस्य विमोचनं कथं, पापात् विमोचनं कथम् इत्यादि धर्मसन्देहाः तस्य मनसि आसन्। एतावत्पर्यन्तं बहु श्रीकृष्णः बहून् विषयान् तस्य पुरतः उपस्थापितवान्। लोके कर्मनिष्ठा का भवति, ज्ञाननिष्ठा का भवति इत्येवं सर्वमपि तस्य पुरतः निरूपितवान्। अनन्तरं किम् इदानीं वक्तव्यम्? इदानीं स्वधर्मः आचरणीयः इत्येवम् उक्तवान्। स्वधर्मः आचरणीयः। यदि त्वं स्वधर्माचरणात् विमुखः भविष्यसि तथापि प्रकृतिः त्वां नियोक्ष्यति। इत्येवं किं मिथ्यैव व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति इत्येवम् उक्तवान्। अनन्तरं च ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इत्यपि उक्तवान्। अतः तं शरणं गच्छ। अतः तं शरणं गच्छ इति उक्तवान्। अतः अर्थात् धर्माधर्मविषये चिन्ता मा कुरु। यदि अहं धर्म स्वधर्माचरणे किमपि काचित् हिंसा वर्तते इति चिन्तयतु। हिंसा वर्तते चेदपि त्वं स्वधर्म इति कृत्वा आचर। स्वधर्म इति कृत्वा अर्थात् न केवलं तत् ईश्वरार्पणबुद्ध्या आचर। ईश्वरार्पणबुद्ध्या स्वधर्माचरणं कुरु। करोति चेत् तव पापं वा पुण्यं वा न प्राप्स्यसि। फल फल फलप्राप्तिः एव तत्र न भवति इति अत्र भगवत्शरणागतिः इति कर्मनिष्ठायामपि साधनं भवति, ज्ञाननिष्ठायामपि साधनं भवति। भगवद्भक्तिः अत्यन्तम् आवश्यकी खलु। भगवत्प्रसादेन चित्तशुद्धिः प्राप्यते, ततः एव ज्ञानप्राप्तिः, ज्ञाननिष्ठा इत्यपि अस्माभिः दृष्टम्। अतः भगवत्शरणागतिः कर्मनिष्ठायामपि उपयोगी भवति, एवमेव ज्ञाननिष्ठायामपि उपयुक्ता भवति। एवम् तदेव श्रीकृष्णः अग्रे वक्ष्यति षष्टितमश्लोके। इदानीं षष्टितमश्लोकः अस्माभिः द्रष्टव्यः। श्रीनिवास कृपया पठतु। तथैवाचार्य। सर्वधर्मान् सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य माम् एकं शरणं व्रज। अहं त्वा इत्युक्ते त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इति यत्र पदविभागः। सर्वधर्मान् परित्यज्य अत्र किं वदति? सर्वधर्मान् परित्यज्य मां शरणं व्रज इति वदति। किं तस्य फलं किं भवति? अहं त्वां सर्वपापेभ्यः अपि मोक्षयिष्यामि इति अत्र तत्र स्थूलरूपेण वाक्य रचना वर्तते। अत्र सर्वधर्म अयं श्लोकः अन्तिमः उपदेशः। अयं श्लोकः अन्तिम उपदेशः, उपदेशश्लोकः। अनन्तरं केवलं तस्य किं भवति उपदेशं परिसमाप्य शास्त्रसम्प्रदायं वदति श्रीकृष्णः। तत्र इदं शास्त्रम् अत्यन्तं परमं गुह्यं शास्त्रम्, अस्य अध्यापकस्यापि फलं भवति, श्रोतॄणामपि फलं भवति इति फलश्रुतिः अग्रिमश्लोकेषु। परन्तु अयं श्लोकः अन्तिमश्लोकः उपदेशवाक्येषु अन्तिमं वाक्यम्। उपदेशवाक्येषु अन्तिमं वाक्यम् अयं श्लोकः। अत्र सर्वधर्मान् परित्यज्य इत्यत्र अत्र अत्यन्तं मुख्यः श्लोकः।
कस्मात् कारणात् इत्युक्ते अनेके व्याख्याकाराः बहुविधाः व्याख्याः कृतवन्तः। अद्वैतसम्प्रदाये स्थिताः व्याख्याकाराः अपि शङ्कराचार्य भाष्यात् किञ्चित् भाष्येण सह भिन्नरीत्या अपि व्याख्यानं कृतवन्तः, यथा मधुसूदनसरस्वती महाशयः, शङ्करानन्दमहाशयः इत्यादि जनाः। अत एव अयं श्लोकः किञ्चित् जागरूकतया द्रष्टव्यः। सर्वधर्मान् इत्यत्र शङ्कराचार्याः वदन्ति, धर्मान् अधर्मान् इत्यपि वदन्ति, धर्मान् च अधर्मांश्च वदन्ति। अनन्तरं च परित्यज्य इत्यस्य सन्न्यस्य सर्वकर्माणि इति ते वदन्ति। सर्वकर्माणि सन्न्यस्य अर्थात् सर्वकर्मसन्न्यासं तैः उच्यते, शङ्कराचार्यैः सर्वकर्मसन्न्यासं तैः उच्यते। अनन्तरं किं, माम् एकं शरणं व्रज, तत्सर्वमपि समीचीनमेव। माम् एकम् इत्युक्ते मां सर्वात्मानं सर्वभूतस्थितमिति शरणं व्रज, शरणम् आगच्छ। एवम् अनन्तरं किं भवति, अहं त्वा सर्वपापेभ्यः धर्माधर्मबन्धनरूपेभ्यः इति शङ्कराचार्याः लिखन्ति। अर्थात् धर्माचरणे अपि बन्धनं भवति, अधर्माचरणे अपि बन्धनं भवति खलु। अहं त्वां मोक्षयिष्यामि। कस्मात् कारणात् इत्युक्ते सर्वकर्मसन्न्यासः कृतः खलु। सर्वकर्मसन्न्यासः कृतश्चेत् धर्माधर्मप्रसक्तिः एव न भवति। परन्तु अर्जुनः क्षत्रियः सन्न्यासाश्रमस्य निषेधः वर्तते। सन्न्यासाश्रमः तस्य न तत्र उपयुक्तः खलु। न तत्र सः अधिकारी अपि नास्ति। सः सन्न्यासाश्रमस्वीकरणे अधिकारी अपि नास्ति। अतः किं वक्तव्यमत्र इति यदि वयं मधुसूदनसरस्वत्याः व्याख्यानं पश्यामः चेत्, अत्र मधुसूदनसरस्वती किं लिखन्ति व्याख्यायाम्, अत्र किम्, अत्र सर्व कर्मपरित्यागः अत्र न विधीयते इति ते लिखन्ति। अर्जुनस्य विषये सर्वाणि कर्माणि परित्यज इति कथं वक्तुं शक्नोति परमात्मा। श्रीकृष्णस्य उद्देशः कः, अर्जुनः युद्धे नियोजयितव्यः, अर्जुनः युद्धे स्वधर्मे नियोजयितव्यः। किं मां नियोजयसि केशव इति श्रीकृष्णः अर्जुनः उक्तवान् खलु। एवम् अर्जुनः युद्धे नियोजितव्यः। एवं स्थिते श्रीकृष्णः कथं वक्तुं शक्नोति त्वं सर्वकर्मसन्न्यासं कुरु इति। त एव मधुसूदनसरस्वती आचार्याः लिखन्ति, किम्, अत्र कर्मपरित्यागः नात्र विधीयते यदि वयं पश्यामः चेत्। तेषां वाक्यं पश्यामः चेत्, धर्मपदं सर्वधर्म परित्यज्य न धर्माणाम्, अत्र ओके, तत्र सर्वधर्मान् परित्यज्य इति तेषां स्वधर्म आदरसम्भवेन तन्निवारणार्थम् इतरेतर एकं वाक्यं वर्तते। एतेन उपास्तं सर्वधर्मान् परित्यज्य न हि अत्र कर्मत्यागो विधीयते। मधुसूदनसरस्वत्याः वाक्यं, न हि अत्र कर्मत्यागो विधीयते, अपि तु विद्यमानेऽपि कर्मणि, कर्म करोति चेदपि, विद्यमानेऽपि कर्मणि इत्युक्ते कर्म करोति चेदपि, अर्जुनः कर्म करोति चेदपि किं, विद्यमाने विद्यमानेऽपि कर्मणि तत्र अनादरेण शरणतामात्रं, तत्र अनादरेण इत्युक्ते अहं किमपि कर्म करोमि, कर्मणि आदरः मास्तु इत्युक्ते कर्मफलविषये चिन्ता मास्तु इति। कर्मणि आदरः मास्तु इत्युक्ते कर्मफलविषये चिन्ता मास्तु इति अत्र विषयः। विद्यमानेऽपि कर्मणि तत्र अनादरेण भगवदेकशरणतामात्रम् इति विधीयते। भगवदेकशरणतामात्रम्, अहं ईश्वरस्य शरणं प्राप्तवान् अस्मि, मया किमपि चिन्तनीयं न। धर्माधर्मविषये अर्थात् सर्वधर्मान् परित्यज्य इत्यत्र फलविषये चिन्तां परित्यज्य इति। फलविषये अहं धर्माधर्मविषये चिन्तां परित्यज्य अहं युद्धं करोमि, हिंसा भवति, तद् किं हिंसा भवति चेत् अहं पापं प्राप्स्यामि इत्येवं चिन्ता मास्तु इति श्रीकृष्णस्य
वचनम् इति अन्ये व्याख्याकाराः उक्तवन्तः। यद्यपि शङ्कराचार्यः सन्न्यस्य सर्वकर्माणि इति उक्तवन्तः, तथापि प्रसक्तिः सन्न्यासस्य प्रसक्तिः नास्ति खलु। अर्जुनः युद्धे नियोजयितव्यः इति कृत्वा अत्र उपक्रमोपसंहारौ इति वयं पश्यामः चेत् उपक्रमः अपि एवमेव अस्ति, उपसंहारः अपि एवमेव अस्ति खलु। युद्धे नियोजयितव्यः इति, अतः स एव अर्थः युज्यते इति अस्माभिः अपि अङ्गीकर्तव्यमिति अहं मन्ये। अत एव मधुसूदनसरस्वती आचार्याः अपि अत्यन्तं भक्त्या किं वदन्ति, अत्यन्तं भक्त्या शङ्करभाष्येण सह मम व्याख्या भिद्यते, तथापि तेषां किम् अनादरमिति अनादरः इति मा चिन्तयतु इति ते लिखन्ति। तेषां वाक्यमेवम् अस्ति, मधुसूदनसरस्वत्याः वाक्यम् एवमस्ति, भाष्यकृतस्तु सर्वधर्मान् परित्यज्य इति सर्वकर्मसन्न्यासानुवादेन मामेकं शरणं व्रज इति ज्ञाननिष्ठा उपसंहृता इत्याहुः। अत्र शङ्कराचार्याः किं वदन्ति, सर्वधर्मान् परित्यज्य इत्यत्र सर्वाणि कर्माणि परित्यज्य सर्वकर्मसन्न्यासस्य अनुवादेन मामेकं शरणं व्रज इति ज्ञाननिष्ठा उपसंहृता इति ते वदन्ति। ज्ञाननिष्ठा अत्र उक्ता इति ते वदन्ति खलु। परन्तु ज्ञाननिष्ठा, अर्जुनाय ज्ञाननिष्ठा न युज्यते, अर्जुनस्य अधिकारः अपि नास्ति। अतः यद्यपि ते मधुसूदनसरस्वती शङ्करानन्द इत्यादयः ते भिन्नरूपेण व्याख्यां कृतवन्तः, तथापि किञ्चिदिव अपोलोजेटिक् रूपेण वदन्ति। मधुसूदनसरस्वत्याः वाक्यमेवं वर्तते, अभिप्रायवर्णने केवयं वराकाः। हू आर् वी टु फैण्ड् फाल्ट् वित् भगवान् इत्युक्ते शङ्कराचार्य, भगवत्पाद इति वदामः खलु। अत एव भगवदभिप्रायवर्णने के वयं वराकाः, हू आर् वी सम् स्माल् फलोस्, वराकाः इत्युक्ते सम् स्माल् फलो, वराकाः, के वयं वराकाः, हू आर् वी स्माल् फलोस् टु फैण्ड् फाल्ट् वित् आर् टु टाक् अबौट् शङ्करभाष्यमिति वचो वराकाः इति। एवम् अतो अहं तु एतद् बाल्यं यदिह कृतवान् अस्मि, अहम् अत्र बाल्यं कृतवान् अस्मि, बाल्यम् इत्युक्ते साहसं कृतवान् अस्मि। शङ्कराचार्याणां भाष्यम् एकरूपेण वर्तते, अहम् भिन्नरूपेण व्याख्यां कृतवान्। एवम् अहं साहसं कृतवान् अस्मि इति। अहं तु एतद् बाल्यं यदिह कृतवान् अस्मि, कथमपि अहेतुस्नेहानां तदपि कृतकायैव महताम् इति महान्तः अनुगृह्णन्तु इति यथा वयं वदामः, अनेन रीत्या मधुसूदनसरस्वती लिखति अत्र। अतः अत्र किं ज्ञातव्यं, धर्माधर्माणां बुद्धिः धर्माधर्माणां फलविषये चिन्तां मा कुरु, अहं त्वां सर्वपापेभ्यः माम् एकं शरणं व्रज इत्युक्ते माम् एकं, तत् सर्वं समीचीनमेव, माम् इत्युक्ते सर्वात्मानं सर्वभूतस्थितम् एकं शरणं व्रज, शरणं प्रापय इत्येवम् उदाहरणतया धर्माधर्मविषये चिन्तां मा कुरु। उदाहरणतया युद्धक्षेत्रे किं भवति, कर्णस्य रथचक्रं भूमौ स्थगितमस्ति, तदानीं कर्णः तस्य उत्थापने तत्र व्यापृतः आसीत्। तदानीं श्रीकृष्णः किं वदति, बाणं मोचय इति वदति। संधानमेव न, तस्य बाणप्रयोगः कुरु इति वदति। बाणप्रयोगं कथं करिष्यामि इति अर्जुनः वदति, परन्तु पुनः श्रीकृष्णः वदति सः आततायी, सः हन्तव्यः इति वदति। एवम् एतादृशीं चिन्तां मा कुरु इति। तथापि अर्जुनः करोति कदा कदा, परन्तु अत्र विषयः धर्माधर्मविषये चिन्तां मा कुरु इति। गुरूणां सह युद्धं कथं करिष्यामि इत्यस्मिन् विषये अपि चिन्तां मा कुरु, तस्य फलविषये चिन्तां मा कुरु। अहम् इत्युक्ते अहं सर्वधर्माणां रक्षकः, शाश्वतधर्मगोप्ता इति श्रीकृष्ण अर्जुनः एव पूर्वम् उक्तवान्। त्वं शाश्वतधर्मगोप्ता इति 11 अध्याये अर्जुनः एव श्रीकृष्णमुद्दिश्य उक्तवान् खलु। एवम् अहं अर्थात् त्वां सर्वपापेभ्यः, अर्थात् धर्म अधर्मरूप बन्धनरूपेभ्यः, शङ्कराचार्याणां भाष्यमपि युक्तमेव तत्र, धर्माधर्मबन्धनरूपेभ्यः
स्वधर्माचरण समये यदि ईश्वरार्पणबुद्ध्या त्वं करोषि चेत् मम शरणं व्रज इत्युक्ते ईश्वरार्पणबुद्ध्या कर्माणि कुरु इति। मम शरणं व्रज इत्यत्र अत्र अर्थः कः? ईश्वरार्पणबुद्ध्या कर्माणि कुरु इति। एवं सर्वपापेभ्यः अहं मोक्षयिष्यामि। अत्र शङ्कराचार्याणां वाक्यमपि अङ्गीकर्तव्यमेव। ते लिखन्ति आत्मभावप्रकाशीकरणेन इति लिखन्ति। शनैः शनैः चित्तशुद्धिं प्राप्नोति। चित्तशुद्धिं प्राप्य अनन्तरं ज्ञाननिष्ठायोग्यतालक्षणां सिद्धिं प्राप्नोति। ज्ञाननिष्ठायोग्यतालक्षणा सिद्धिः इति पूर्वश्लोकेषु अत्र भाष्ये एकः प्रयोगः आसीत् शङ्कराचार्याणाम्। एवं आत्मभाव प्रकाशीकरणेन कर्म केवलं कर्मयोगानुष्ठानेन एव आत्मभावस्य प्रकाशः न भवति। चित्तशुद्धिं प्राप्नोति, अनन्तरं ज्ञाननिष्ठायाम् अधिकृतो भवति। एवं क्रमेण आत्मज्ञानं प्राप्स्यति इति अत्र विषयः। शङ्करानन्दव्याख्यायामपि एवमेव वर्तते। शङ्करानन्दव्याख्यायामपि ते लिखन्ति अत्र साक्षात् कर्मपरित्यागः नोक्तः। कर्मपरित्यागः नोक्तः कस्मात् कारणात् इत्युक्ते अत्र अर्जुनः अत्र श्रोता खलु, अर्जुनः एव वक्तव्यः। एवं तु अपि तु ते लिखन्ति अत्र कर्मपरित्यागः नोक्तः, अपि तु लक्षणया कर्मफलसन्न्यासः एव उक्तः इति। लक्षण इति वयं जानीमः खलु। लक्षण अभिधा लक्षण व्यञ्जना इति त्रिविधाः अर्थाः खलु। लक्षण इत्युक्ते फिगरेटिव्लि इति। फिगरेटिव्लि वी हेव् टु टेक् द मीनिङ्ग्। कर्मसन्न्यासः इत्युक्ते कर्मफलसन्न्यासः इति लक्षणया स्वीकर्तव्यम्। गङ्गायां घोषः इत्युक्ते गङ्गानद्यां घोषः इति न स्वीकुर्मः। गङ्गानद्याः तीरे अत्यन्तं पार्श्वे एव गङ्गाकूले एव घोषः इति वयम् अर्थं स्वीकुर्मः खलु। अनया एव रीत्या ये अत्रापि लक्षणया अर्थः स्वीकरणीयः इति शङ्करानन्द भाष्ये अपि एवं शङ्करानन्दव्याख्यायामपि एवं वर्तते। तत् क्लियर् सम्यक् अवगतमिति मन्ये। अत्र सर्वधर्मान् परित्यज्य इत्युक्ते सन्न्यासः न उक्तः, परन्तु धर्माधर्मविषये चिन्तां मा कुरु। धर्माधर्माणां तव स्वधर्माचरणसमये तस्य फलं किं भवति, फलं अहं पुण्यं प्राप्स्यामि वा पापं प्राप्स्यामि वा इति चिन्तां मा कुरु, मां शरणं व्रज, अर्थात् ईश्वरार्पणबुद्ध्या कर्माणि कुरु इति अत्र विषयः। मुख्यः श्लोकः। अनन्तरश्लोकं पठतु श्रीनिवास। इदं ते नातपस्काय। तथैव आचार्य। इदं ते नातपस्काय नाभक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति। न च अशुश्रूषवे वाच्यं न च अशुश्रूषवे वाच्यम् इत्युक्ते न च अशुश्रूषवे, अशुश्रूषुः शब्दस्य चतुर्थी एकवचनम् अशुश्रूषवे इति। अशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति। अत्र पदविभागः एवमस्ति। इदं ते इत्युक्ते तुभ्यं, ते ते त्वया अत्र न अतपस्काय। अतपस्काय इत्युक्ते यः तपस्वी न भवति। प्रथमं पदविभागं कुर्मः। इदं ते न अतपस्काय न अभक्ताय कदाचन न च अशुश्रूषवे वाच्यं न च मां यः अभ्यसूयति। अत्र चत्वारः कण्डीषन्स्, चत्वारः विषयाः तत्र उक्ताः। प्रथमं तपस्कः भवतु। तपस्कः इत्युक्ते तपोयुक्तः। तपस्कः इत्युक्ते तपोयुक्तः। तपस्वी इत्युक्ते तप इत्युक्ते तपशब्दस्य अर्थः कः? विचारणे, तपविचारणे इति कथं खलु। युक्तायुक्तविषयेषु विचारं कृत्वा विचार्य सम्यक् विचार्य निर्णयं करोति इति तत्रापि। अथवा तपः इति किं, तपः इति किम् इति पूर्वाध्यायेषु उक्तं। वाचिक कायिक मानसतपम् इति, सात्विक राजस तामसफलम् इति, तामस तपः इति। अत्र यस्य सात्विकं यस्य शारीरं वाचिकं मानसं तपः वर्तते, यः सात्विकं तपः आचरति, सात्विकं तपः आचरति, तस्मै वक्तव्यम् इति। न च अतपस्काय न वक्तव्यम्। एवमेव भक्तः भक्तिः अपि अत्र अपेक्षिता। कश्चित् भक्तः भवति परन्तु तपस्कः न भवति, तस्मै यदि उच्यते चेदपि प्रयोजनं नास्ति। अल्पमेव प्रयोजनं भवति। अशुश्रूषुः भवति। भक्तिः वर्तते
परन्तु अशुश्रूषु अर्थात् अस्मिन् विषये शुश्रूषा इत्युक्ते श्रोतुमिच्छा सः भक्तः एव परन्तु तस्य चिन्ता कुत्र अस्ति तस्य आस्था कुत्र अस्ति इत्युक्ते अहं यज्ञं करिष्यामि एतद् व्रतं करिष्यामि एवं किमपि कस्मिंश्चित् रिचुवल् अथवा व्रते तस्य आस्था वर्तते न तु ज्ञानविषये कर्म कर्म एव कर्मनिष्ठः भवति अथवा कर्मठः भवति परन्तु ज्ञानविषये चिन्ता तस्य मनः प्रवर्तते न प्रवर्तते एव तस्मै यदि वदामः तस्मै अपि किञ्चित् प्रयोजनं भवति न च मां योऽभ्यसूयति कश्चित् असूयापरः वर्तते असूया इत्युक्ते गुणेषु दोषाविष्करणम् असूया इति खलु यद्यपि भगवान् एवं अत्यन्तं विस्तरेण उक्तवान् ज्ञाननिष्ठा एवमस्ति कर्मनिष्ठा एवमस्ति इति अत्यन्तं दयं कृपालुतया उक्तवान् खलु तथापि कश्चित् भगवतः शत्रुः भवति शत्रुः इत्युक्ते अनादरेण इट्स् आल् नान्सेन्स् इति अद्य बहवः एतादृशाः जनाः सन्ति एवं न च अभ्यसूयते तस्मै कदापि न वक्तव्यं तस्मै कदापि न वक्तव्यम् इति श्रीकृष्णस्य किम् आदेशः इदं ते न तपस्काय तपः इति शब्दस्य अन्यः अपि अर्थः अपि वर्तते किं कर्तव्यपालने स्वधर्माचरणसमये कश्चित् अथवा धर्माचरणसमये अनेके कष्टाः उत्पद्यन्ते खलु तेषां सर्वेषाम् अर्थात् कर्माचरणसमये उत्पद्यमानानां कष्टानां किं प्रसन्नतापूर्वकं सहनं तपः इत्यपि एकः व्याख्याकारः लिखितवान् तदपि उत्तममिति मन्ये एवमेव न अभक्ताय तपस्वी अपि भवति तपस्वी अपि भवतु भक्तः अपि भवतु इति तपस्वी भवति भक्तः अपि भवति चेत् वक्तव्यं तस्मै वक्तव्यं शुश्रूषुः भवति चेत् वक्तव्यम् अशुश्रूषवे अशुश्रूषवे खलु शम्भुः शम्भवे इति खलु एवं गुरुः गुरवे इति वत् अशुश्रूषवे न वाच्यम् अद्यतनकाले अनेके जनाः अशुश्रूषवः एव भवन्ति यद्यपि तेषां कर्मसु आदरः वर्तते परन्तु तत्रापि यज्ञयागादिषु वा किमपि चण्डीयागम् इत्यादि विषये याग इत्यादि विषये वा तेषाम् आस्था भवति परन्तु ज्ञानविषये भगवद्गीतायाः अध्ययनविषये वा उपनिषदाम् अध्ययनविषये वा तेषां रुचिः न भवति इति न अशुश्रूषवे वाच्यं न च मां यः अभ्यसूयति माम् अभ्यसूयति इत्युक्ते अयं प्राकृतः किं वदति इति अयं प्राकृतः जनः इति मत्वा माम् अभ्यसूयति मम निन्दां करोति यथा शिशुपालः वर्तते दन्तवक्रः वर्तते दुर्योधनः वर्तते कर्णः वर्तते एतादृशाः जनाः तेभ्यः उक्त्वापि किमपि प्रयोजनं नास्ति तेभ्यः न वक्तव्यं ते तूष्णीं परिहासं कृत्वा गच्छन्ति एवं ते तादृशेभ्यः जनेभ्यः न वक्तव्यम् इति अत्र विषयः तपस्वी भवतु शुश्रूषुः भवतु एवमेव अनसूयुः भवतु भक्तः अपि भवतु एवं भवति चेत् वक्तव्यम् इति अत एव अत्र नीलकण्ठव्याख्यायाम् एकम् उत्तमं वाक्यं तत्र उदाहृतमस्ति तत्र नीलकण्ठव्याख्यायां कुत्र यास्क निरुक्तात् एकं वाक्यं तत्र उदाहृतमस्ति वाक्यमेवमस्ति विद्याः वै ब्राह्मणमाजगाम प्रायः पूर्वमपि एकवारम् अहम् उक्तवान् इति मन्ये विद्याः वै ब्राह्मणमाजगाम गोपायमासेवधिष्ठेऽहमस्मि असूयकाय अमृजवे अयताय न मा ब्रूय अवीर्यवती यथा स्याम् तत्र विषयः किं कः इत्युक्ते विद्या ब्राह्मणं विद्या ह वै इत्युक्ते प्रसिद्धः इदं प्रसिद्धम् अयं प्रसिद्धः विषयः इति विद्या उशन् ह वै वाजस्रवसः इत्यत्र प्रसिद्धः इति ह वै इति शब्दयोः अर्थः प्रसिद्धः इति विद्या इत्युक्ते ब्रह्मविद्या ब्राह्मणः ब्रह्मविद्या ब्राह्मणस्य समीपम् आगत्य ब्राह्मणः इत्युक्ते न केवलं जातिब्राह्मणः इति न कश्चित् विद्वान् आत्मज्ञानी इति चिन्तयतु आत्मज्ञानसम्पन्नः इति विद्या कुतः इत्युक्ते इदानीन्तनकाले सर्वत्र जागरूकतया वक्तव्यम् एवं
ब्रह्मविद्या ब्राह्मणं समीप्य पृच्छति गोपाय माम् गोपाय माम् इत्युक्ते मां सम्यक् रक्षय मम रक्षां करोतु मम रक्षां करोतु सेवधिष्ठेऽहमस्मि अहं ते सेवधिः अस्मि अहं तव निधिः इव दिस् इस् द ग्रेटेस्ट् निधि दिस् इस् द ग्रेटेस्ट् ट्रेजर् वेदान्त इस् अवर् ग्रेटेस्ट् ट्रेजर् सो तदेव तत्र यास्काचार्याणां वाक्यमस्ति विद्याः वै ब्राह्मणमाजगाम यास्काचार्याः अपि पूर्वश्लोकम् उट्टङ्कितवन्तः पूर्वश्लोकम् अथवा पूर्ववाक्यम् उदाहरणरूपेण दत्तवन्तः एवं विद्याः वै ब्रह्मविद्या ब्राह्मणस्य समीपम् आगत्य अथवा विद्वत् समीपम् आगत्य वदति मां गोपाय मां रक्षय सम्यक् रक्षय कथं रक्षणीयम् इत्युक्ते यः योग्यः भवति तस्मै वक्तव्यम् अयोग्याय उक्तं चेत् तत् सः परिहासं कृत्वा गच्छति इति अत्र अस्माकं शास्त्रसम्प्रदायः एवमासीत् अस्मिन् श्लोके किं पश्यामः इत्युक्ते य उपदेशः समाप्तः यः सन्देशः कृष्णेन दातव्यः आसीत् सः सन्देशः समाप्तः इदानीं शास्त्रसम्प्रदायविषये श्रीकृष्णः वदति कस्मै वक्तव्यं कस्मै न वक्तव्यम् इति अत्र कथं रक्षणं करोति कथं रक्षणं भवति इत्युक्ते योग्याय उपदिष्टं चेत् रक्षणं भवति योग्याय विद्या उपदिष्टा चेत् तत् तदेव उत्तमं कर्म इति एवम् उत्तमं कर्म इत्युक्ते उत्तमं तदेव उत्तमम् इति योग्याय एव वक्तव्यं न तु अयोग्याय वक्तव्यम् इति अत्र स्क्रीनिङ्ग् आफ् स्टूडेण्ट्स् इति वक्तुं शक्नुमः एवं न च अशुश्रूषवे वाच्यं न च मां योऽभ्यसूयते इति युक्ताय उपदिष्टा चेत् वीर्यवती भवति इति युक्ताय उपदिष्टा चेत् विद्या वीर्यवती भवति अत एव सः वीर्यं करवावहै इति वदामः खलु विद्या वीर्यवती भवति इत्यस्य अर्थः कः विद्या वीर्यवती भवति इत्युक्ते मीनिङ्ग्फुल् भवति अर्थात् गुरुः शिष्यः द्वौ अपि तत्र विद्यया बलं प्राप्नुवन्ति विद्यया बलं कीदृशं बलम् इत्युक्ते नैतिकं बलं प्राप्नुवन्ति आध्यात्मिकं बलं प्राप्नुवन्ति गुरुः शिष्याः सर्वे सर्वे अपि एवं प्राप्नुवन्ति इति अनन्तरश्लोकं पठामः श्रीनिवास य इदं य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः। पूर्वश्लोके एकः अन्यः विषयः अपि तत्र न इति शब्दः न तपस्काय न भक्ताय न च शुश्रूषवे न च मां योगेषु इति नै शब्दः चतुर्भिः अपि विशेषणैः तत्र सम्बध्यते चतुर्भिः अपि विशेषणैः सम्बध्यते यदि एकमपि नास्ति चेत् तत्र फलं न भवति मुख्यतः यः अभ्यसूयति तस्मै उच्यते चेत् फलं किमपि न भवति इति भक्ताय शुश्रूषवे किमपि किञ्चित् फलं भक्ताय अथवा तपस्काय परन्तु अशुश्रूषवे तथापि किञ्चिदेव फलं भवति परन्तु अभ्यसूयति असूयापरः यः वर्तते तस्मै कदापि न वक्तव्यम् इति अत्र ज्ञातव्यम् न इति शब्दः सर्वैः विशेषणैः अपि तत्र सम्पद्यते इति ज्ञातव्यम् अनन्तरश्लोके एवमस्ति शब्द पदविभागः एवमस्ति यः इदं परमं गुह्यं मद्भक्तेषु अभिधास्यति भक्तिं मयि परां कृत्वा माम् एव एष्यति मामेव एष्यति एव एष्यति एवैष्यति असंशयः मामेव एष्यति असंशयः इति यः अत्र किम् अत्र विषयः कः अत्र अध्यापकः यः कश्चित् अध्यापकः भवति वेदान्तशास्त्रस्य अध्यापकः भवति तस्य किं फलं भवति इति अत्र विषयः सम्प्रदायस्य प्रवर्तकः वर्तते खलु गुरुः कश्चित् वर्तते तस्य किं भवति सम्प्रदायप्रवर्तकाय किं भवति को लाभः इति अत्र विषयः यः इत्र भक्तिं मयि परां कृत्वा इति अत्र यः अनन्तरं यः मयि भक्तिं परां कृत्वा इति अत्र तृतीयः पादः प्रथमे एव स्वीकर्तुं शक्नुमः यः मयि परां भक्तिं कृत्वा परमं गुह्यं मद्भक्तेषु अभिधास्यति इति मयि परां भक्तिं कृत्वा
भक्तिः कीदृशा भक्तिः इत्युक्ते नीलकण्ठव्याख्यायाम् अद्वैतलक्षणां परां भक्तिं कृत्वा इति ते लिखन्ति। अद्वैतलक्षणा भक्तिः। अत्र भक्तियोगे अपि अनन्यभक्तिः इत्यपि अस्माभिः पठिता खलु। अर्थात् अद्वैतलक्षणा भक्तिः। अहं परमात्मनः अभिन्नः इति ज्ञात्वा तस्य प्रेम्णा भक्तिः करणीया इति खलु। भक्तिः इत्युक्ते भक्तिस्वरूप अत्यन्तं प्रेमस्वरूप इति साप्यस्मिन् परमप्रीतिरूप परमप्रेमरूप इति नारदभक्तिसूत्रेषु वर्तते। भक्तिः इत्युक्ते परमप्रेम परमप्रेमरूप इति। एवं भक्तिं मयि परां कृत्वा परां भक्तिम् इत्युक्ते अद्वैतलक्ष पराभक्ति। सामान्यभक्तिः इत्युक्ते द्वैतभक्तिः। परन्तु पराभक्तिः इत्युक्ते अद्वैतभक्तिः। सामान्यभक्तिः इत्युक्ते सामान्यरीत्या भक्तिः इत्युक्ते अहमन्यः भगवान् ईश्वरः अन्यः इति तत्र द्वैतबुद्धिः वर्तते। परन्तु अद्वैतबुद्धिः कदा भवति? अत्र पराभक्तिः इत्युक्ते अद्वैतभक्तिः इति अत्र एवं परया भक्त्या इदं परमं गुह्यं परमं परमं उत्कृष्टं कस्मात् कारणात् उत्कृष्टम् इत्युक्ते अत्र आत्मज्ञानविषयकम् आत्मज्ञानः इत्युक्ते मोक्षप्राप्तेः साधनं खलु। मोक्षपुरुषार्थसाधकम् एतत् यत् अस्मिन् शास्त्रे यत् शास्त्रम् अस्मिन् ग्रन्थे उक्तमस्ति तत् शास्त्रं मोक्षपुरुषार्थसाधकं शास्त्रम् इति। अत एव गुह्यं रक्षणीयम् अत्यन्तं गोपनीयं रक्षणीयम् इति मद्भक्तेषु अभिधास्यति। भक्ताः सर्वेपि ज्ञानिनः अपि भवेयुः इति श्रीकृष्णस्य आशयः एव दृश्यते। भक्ताः केवलं भक्त्या एव तुष्टिं न प्राप्नुयुः अपि तु ज्ञानमपि प्राप्नुयुः इति श्रीकृष्णस्य अभिलाषः वर्तते इति भाति। मद्भक्तेषु अभिधास्यति अभिधा धा धातोः अर्थः कः? एकत्र स्थापनं धा इत्युक्ते स्थापनं खलु। एकत्र अभिधास्यति अभिधा धास्यति अर्थात् शङ्कराचार्येण वाक्ये भाष्ये अभिधास्यति इत्यत्र वक्ष्यति इति लिखितमस्ति। ग्रन्थतः अर्थतः स्थापयिष्यति शिष्याणां मनसि सम्यक् स्थापयिष्यति। अर्थतः ग्रन्थतः अर्थतः तेषां मनसि सम्यक् इदं शास्त्रं सम्यक् स्थापयिष्यति। यु आर् प्रापर्लि ड्रिल्लिङ्ग् इन् टु देर् मैण्ड्स् इति। सम्यक् अभिधास्यति अभि इत्युक्ते अभितः धास्यति इत्युक्ते स्थापयति सम्यक् स्थापयिष्यति तेषां मनसि इति। एवं तादृशः पुरुषः किं भवति? माम् एव ऐष्यति। कथं मामेव ऐष्यति इत्युक्ते मां प्राप्नोति इत्युक्ते कथम्? अध्यापनसमये अपि गुरूणां किं भवति? अध्यापनसमये गुरूणाम् अथवा यः कश्चित् आचार्यः भवति गुरुः यः कश्चित् भवति अथवा यः कश्चित् अध्यापकः भवति गुरुः आचार्यः इति इत्यादि उत्तमाः शब्दाः। परन्तु अध्यापकाय अपि किं भवति? अध्यापनसमये अपि विषयस्य अवगाहनं सम्यक् भवति। विषयस्य अवगाहनं सम्यक् भवति। शनैः अध्यापकः अपि चित्तशुद्धिं प्राप्नोति। यदि अध्यापकः सम्यक् भाष्यम् अधीत्य सम्यक् अन्याः व्याख्याः अधीत्य यदि अध्यापकः अध्यापनं करोति तस्यापि किं भवति? तस्य चित्तशुद्धिः भवति इति। चित्तशुद्ध्यनन्तरं शनैः ज्ञाननिष्ठायां तत्र सम्यक् स्थापितो भवति। सोऽपि मामेव एष्यति असंशयः तत्र श्रीकृष्णः किमपि अश्यूरेन्स् एवं संशयः एव मास्तु इति श्रीकृष्णः एवं वदति। अत्र मम चिन्तनम् एवमस्ति। अद्य पूर्वस्मिन् काले अयं सम्प्रदायः आसीत् कस्मै अपि न वक्तव्यमिति। परन्तु इदानीन्तनकाले किञ्चित् वेदान्तशास्त्रं सर्वेभ्यः किञ्चित् वक्तव्यमिति चिन्तनीयमस्ति। कस्मात् कारणात् इत्युक्ते इदानीं सर्वे किं वदन्ति? अस्माकं सनातनधर्मः इत्युक्ते केवलं रिचुवल्स् इति वदन्ति। सनातनधर्मः इत्युक्ते केवलं पालिथिसम् इत्यादि तेषां भावना तेषां मनसि वर्तते। सनातनधर्मः इत्युक्ते कास्टिसम् इति वदन्ति। सनातनधर्मः इत्युक्ते अस्माकं वेदान्तशास्त्रं वर्तते। शास्त्रे एवम् अस्ति इति सर्वेभ्यः यदि वयं वदामः चेत् आधुनिककाले अनेके जिज्ञासवः अपि सन्ति। किं वर्तते वेदेषु, किं वर्तते उपनिषत्सु, किं वर्तते? वयम् एतावत्पर्यन्तं वञ्चिताः
इदं शास्त्रम् अस्मभ्यं न पाठितमस्ति, वयं वञ्चिताः, इदानीं ज्ञातव्यमिति केचन जनाः चिन्मय मिशन्, रामकृष्ण मिशन् इत्यादि स्थलेषु गत्वा ते ज्ञानं प्राप्नुवन्ति। ये ते ज्ञानं प्राप्नुवन्ति ते अपि तस्य किं प्रकृष्टताम् अथवा शास्त्रस्य प्रकृष्टतां ते अपि अङ्गीकुर्वन्ति, ते अपि ज्ञास्यन्ति। न केवलम् अस्माकं जनाः अपि तु पाश्चात्याः अपि। पाश्चात्येषु अपि इदानीन्तनकाले वेदान्ताध्यापकाः केचन सन्ति। पाश्चात्याः यदि अमेरिकायां वयं पश्यामः चेत् वेदांता सोसैटी आफ् कैलिफोर्निया, वेदांता सोसैटी आफ् न्यूयार्क, वेदांता सोसैटी आफ् शिकागो इति सर्वत्र वेदांता सोसैटी इति वर्तते। तत्र अध्यापकाः अपि पाश्चात्याः एव सन्ति। न तु अस्माकं जनाः अपि केचन सन्ति, परन्तु पाश्चात्याः अपि वेदान्तशास्त्राध्यापकाः सन्ति। एवं वेदान्तशास्त्रस्य प्रचारः भवति। प्रायः अत एव विवेकानन्दमहाशयः उक्तवान्, प्रायः 50 प्राक् 50 प्राक् विवेकानन्दः किम् उक्तवान्? वेदान्तशास्त्रम् आगामिकाले सर्वेषां जनानां, प्रपञ्चे सर्वेषां जनानां धर्मः भवति। इट् इस् द रिलिजन् आफ् द फ्यूचर् इति तैः उक्तम्। वेदान्त इस् द रिलिजन् आफ् द फ्यूचर् इति। अत एव वेदान्तशास्त्रं केवलं शुश्रूषवे एव वाच्यं केवलं इति अस्मिन् विषये किञ्चित् चिन्तनीयमस्ति। यदि सर्वेभ्यः वयं वदामः चेत् केचन जनाः शृण्वन्ति, केचन जनाः जिज्ञासवः अपि सन्ति, ज्ञास्यन्ति, ओ अत्र किमपि वर्तते इति, ते अपि ज्ञास्यन्ति इति मम मतिः। वराकाः के वयं वराकाः इति यथा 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 मधुसूदनाचार्याः उक्तवन्तः, कोऽहं वराकः इति मया अपि वक्तव्यम्। कोऽहं वराकः शास्त्रसम्प्रदायविषये व्याख्यां कर्तुं कः अहं वराकः इति मया अपि वक्तव्यम् इति मत्वा इदानीं विरमामः इति मन्ये। अत्र कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। श्रीनिवासः? प्रश्नः नास्ति आचार्य। तर्हि अत्र विरमामः। हरिः ओम् तत्सत्।